कालमवस्थां च वसन्तिं मधुसूचं च आचारो व्यवहारश्च प्रायश्चितं विधीयताम्। ॐ श्री स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। भूतप्रेत पिशाचागेर् भयं कदापि नाप्नुयात्। यदृक्षन्तः परित्यज्य हरिभक्तः सुखं वसेत्। शुभाशुभप्रसङ्गेषु महिमा सहितं जनः पवित्रं सहजानन्द नामावलिं पठेत् तथा। कालो वा कर्म वा माया प्रभेदेनैव कर्हिचित्। अनिष्टकरणे नूनं सत्सङ्गाश्रयशालिनः। ॐ श्री स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। अयोग्यविषयाश्चैवम् अयोग्यव्यसनानि च आशक्तः सन्परित्यज्य सत्सङ्गमाश्रितैः जनैः सदा। नैव मन्यते कर्तृत्वं कालकर्माणि कस्यतु। मन्यत् सर्वकर्तारम् अक्षरपुरुषोत्तमम्। विपत्तिषु दरिद्र्यं प्रार्थनं यत्तमाचरेत्। भजत् दृढविश्वासम् अक्षरपुरुषोत्तमे। ॐ श्री स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। त्यागश्रमेच्छुना दीक्षा ग्राह्या ब्रह्माक्षरात् गुरो। ब्रह्मचर्यं सदा सर्वैः पाल्यं त्यागिभिरष्टः। त्यागो न केवलं त्यागो भक्तिमयस्वयम्। परित्यागो जयं प्राप्तुम् अक्षरपुरुषोत्तमम्। आत्मोपासनसिद्धान्ता सर्वजीवाहितावः। दुःखविनाशकारिणे परमसुखदायकाः। ॐ श्री स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। एतच्छास्त्रानुसारेण यः प्रीत्या श्रद्धया जनः आत्मोपासनयोद्राढ्यं प्रकुर्यात् स्वस्य जीवने। हरे प्रसन्नतां प्राप्य तत्कृपाभाजनो भवेत्। जीवन्नेवं स्थितिं ब्राह्म्यं शाश्वतावाप्नुयात् स च। धर्मैकान्तिका सदृष्टिम् आप्नोते दिव्यमक्षरम्। शाश्वतं भगवद्धामं मुक्तिम् आत्यन्तिकं सुखम्। ॐ श्री स्वामिनारायणाय अक्षरपुरुषोत्तम